Om Brahma Vadino Vadante Kinchataraha Tranan Chataraha Tratamiti Yadevi Suchaturdha Hotaraha Tena Chataraha Taraha Kaspa Chataraha Tara Vichante Tachataraha Tranan Chataraha Tratam Soma Vichataraha Tara Agnif Panchahota Dhata Shuddhota Indras Saptahota Prajapatirdashahota Yajevan Chaturhotranam Radhyam Veda Radhnotyeva Yajeshamevam Bandhutam Veda Bandhaman Bharati Yajeshamevam Klaptim Veda Kalpatesmai Yajeshamevam Ayatanam Veda Ayatanavan Bharati Yajeshamevam Pratishtham Veda Pratyeva Tishthati Brahmavadino Vadante Dashahota Chaturhota Panchahota Shuddhota Saptahota Arthakasma Chaturhota Rahuchyanta Iti Indra Vai Chaturhota Indra Kalu Vai Shrestho Devatanam Upadeshanad Ya Evam Indra Gishrestham Devatanam Upadeshanad Veda Vatishtha Samananam Bhavati Tasmachreshthamajantam prathame naivanu buddhyante Ayamaganna Ayamavasaditi Kirtirasya purvagacchati janatamayataha Atho enam prathame naivanu buddhyante Ayamaganna Ayamavasaditi Takshinam pratigraheshyam Saptadashakrittopanyat Atmanamevasaminthe Tejase virjaya Atho prajapatirevainam bhutva pratigranhati Atmanonartyai Yadjenamartijyad vritakum sandhan nirhareran Agni idhrejuhuyad vishahotaram Chaturgrihitenajyena Purastat pratyam tishthanna Pratilomam vigraham Prananevasyopadasayati Yadjenam punarupashikshayuhu Agni idhra eva juhuyad vishahotaram Chaturgrihitenajyena Paschatrangasinaha Analomam vigraham Prananevasmaikalpayati Prajaschitti vaghote tyurutumukharutu mukhe juhoti Tato nevasmai kalpayati Kalpande smaratavaha Klipta asmaratava ayandi Shaddhota vaibhutta Prajapati ridakum sarvamasrajata Samanosrajata Manasodhika yatrimasrajata Tatya yatrinyasa archata Tamalabhata Gayatriya adichandagasya srajata Chandobhyodhisama Tatsamayasa archata Tadalabhata Samrodhiyajogasya srajata Yajurbhyodhivishnam Tadvishnuyasa archata Tamalabhata Vishnoradhyoshadhira srajata Oshadhibhyodhisamam Tatsomayasa archata Tamalabhata Somadadhi prasona srajata Pashubhyodhendram Tadindranyasa archata Tadenannati prachyavata Indra ivayasasvi bhavati Ya evam veda Nainayasoti prachyavate Yadva idankincha Tatsarvamuttana evangirasas pratyagrunhat Tadenam pratigrihitannahinat Yatkinta pratigrunhiyat Tatsarvamuttanastvangirasas pratigrunhat Vityeva pratigrunhiyat Iyamva uttana angirasaha Anayivaina pratigrunhati Nainakum hinasti Barihisha pratiyadgam vashvamva
एतद्वै पशूनाम् प्रियम् धाम प्रियेणैवैनम् धाम् प्रत्येति यो वा अविद्वान् निवर्तयते विशीर्षा सपात्मामुष्मिल्लोके भवति अथ यो विद्वान् निवर्तयते स शीर्षा विपात्मामुष्मिल्लोके भवति देवता वै सप्तपुष्टिकामान्यवर्तयन्त अग्निश्च पृथिवी च वायुश्चान्तरिक्षम् च आदित्यश्च द्योश्च चन्द्रमाः अग्निर्न्यवर्तयत स साहस्रमपुष्यत पृथिवीन्यवर्तयत सौषधीभिर्वनस्पतिभिरपुष्यत वायुर्न्यवर्तयत समरीचीभिरपुष्यत अन्तरिक्षन्यवर्तयत तद्वयोभिरपुष्यत आदित्योऽन्यवर्तयत स रश्मिभिरपुष्यत ज्योऽन्यवर्तयत सा नक्षत्रैरपुष्यत चन्द्रमान्यवर्तयत सोऽहोरात्रैरर्धमासैर्मासैरऋतुभिः संवत्सरेणापुष्यत तान्वोषान् पुष्यति यागिस्ते पुष्यन् य एवम् विद्वान्नि च वर्तयते परिच तस्य वा अग्नेर्हिरण्यम् प्रति जग्रहुषः अर्धमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै सोऽर्धमिन्द्रियस्यात्मन्नुपाधत्त अर्धमिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वान् हिरण्यम् प्रति गृह्णाति अथ यो विद्वान् प्रति गृह्णाति अर्धमस्येन्द्रियस्यापक्रामति कस्य वै सोमस्य वासः प्रतिजग्रहुषः तृतीयमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै स तृतीयमिन्द्रियस्यात्मन्नुपाधत्त तृतीयमिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वान् वासः प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति तृतीयमस्येन्द्रियस्यापक्रामति तस्य वै रुद्रस्य काम् प्रतिजग्रहुषः चतुर्थमिन्द्रियस्यापाक्रामत् तामेतेनैव प्रत्यगृह्णात् तेन वै स चतुर्थमिन्द्रियस्यात्मन्नुपाधत्त चतुर्थमिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वान् गाम् प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति चतुर्थमस्येन्द्रियस्यापक्रामति तस्य वै वरुणस्याश्वम् प्रतिजग्रहुषः पञ्चममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स पञ्चममिन्द्रियस्यात्मन्नुपाधत्त पञ्चममिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वानश्वम् प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति पञ्चममस्येन्द्रियस्यापक्रामति तस्य वै प्रजापतेः पुरुषम् प्रतिजग्रहुषः षष्ठमिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स षष्ठमिन्द्रियस्यात्मन्नुपाधत्त षष्ठमिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वान् पुरुषम् प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति षष्ठमस्येन्द्रियस्यापक्रामति तस्य वै मनोस्तत्त्वम् प्रतिजग्रहुषः सप्तममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स सप्तममिन्द्रियस्यात्मन्नुपाधत्त सप्तममिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वागस्तल्पम् प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति सप्तममस्येन्द्रियस्यापक्रामति तस्य वा उत्थानस्याङ्गीरसस्याप्राणप्रतिजग्रहुषः अष्टममिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै सोऽष्टममिन्द्रियस्यात्मन्नुपाधत्त अष्टममिन्द्रियस्यात्मन्नुपाधत्ते य एवम् विद्वानप्राणप्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति अष्टममस्येन्द्रियस्यापक्रामति यद्वा इदम् किञ्च तत्सर्वमुक्ता न एवाङ्गेरसः प्रत्यगृह्णात् तदेनम् प्रतिगृहीतम् नाहिनत् यत्किञ्च प्रतिगृह्णीजात् तत्सर्वमुत्तानस्त्वाङ्गीरसः प्रतिगृह्णात्वित्येव प्रतिगृह्णीयात्
Iyamba uttana angirasaha anayivainatrati granhati nainakum hinasti brahmavadino vadante yaddashahotaras satramasata kenate grihapatinardhvan kena praja asrajanteti prajapatinavaite grihapatinardhvan tena praja asrajanta yacchaturhotaras satramasata kena te grihapatinardhvan kena ushadhirasrajanteti some navaite grihapatinardhvan tena ushadhirasrajanta yatpanchahotaras satramasata kena te grihapatinardhvan kenaibhyo lokebhyo suran pranudanta kenaisham pasuna vrinjateti agnina vaite grihapatinardhvan kenaibhyo lokebhyo suran pranudanta tenaisham pasuna vrinjata yatshadhodaras satramasata kena te grihapatinardhvan kenartho na kalpayanteti dhatra vaite grihapatinardhvan tenartho na kalpayanta yatshaptahodaras satramasata kena te grihapatinardhvan kena suvarayan kenevam lokan samatan vanyate aryam navaite grihapatinardhvan tena suvarayan kenevam lokan samatan vanyate yete vai deva grihapatayah kalaya evam vidvan apyanyasya garhapate dikshate avantarameva satrinam ruddhnoti yova aryamanam veda danakama asmai praja bhavanti yajnava aryama aryavasatiriti vaitama huryam prashakum santi aryavasatirbhavati ya evam veda yadva idankincha tatsarvan chaturhotaraha chaturho trubhyodhi yajna nirmitaha saya evam vidvara vipadeta ahameva bhujo veda yashchaturho trenu vedeti sahyeva bhujo veda yashchaturho trenu veda yovi chaturho trinagumho trenu veda sarvasu prajaswannamatti sarvadisho bhijayati prajapatirvaidasho trinagumho taa somashchaturho trinagumho taa agnispanjaho trinagumho taa dhata shaddho trinagumho taa aryava saptaho trinagumho taa ete vaitaturho trinagumho taraha taniya evam veda sarvasu prajaswannamatti sarvadisho bhijayati prajapatis prajasrishvavyastrakumsata sahridayam bhutoshayata atmanaha ityahvayata apah pratyashannan ta agnihotrenaiva yajnakratunopaparyavartanta taah kusindhamupauhan tasmadagnihotrasya yajnakratoh ekartvika chatushkratvohvayata अग्निर्वाजुरादित्यश्चन्द्रमाः ते प्रत्यशृण्वन् ते दर्शपूर्णमासाभ्यामेव यज्ञक्रतुरोपपर्यावर्तन्त त उपौहग्यश्चत्वार्जङ्गानि तस्माद्दर्शपूर्णमासयोर्यज्ञक्रतोः चत्वार ऋत्विजः पञ्चकृत्वोह्वयत पशवः प्रत्यशृण्वन् ते दातुम् मास्यैरेव यज्ञक्रतुनोपपर्यावर्तन्त तौपौहल्लोमछवीम् मागुम् समस्थिमज्जानम् तस्माच्चातुम् मास्यानाम् यज्ञक्रतोः पञ्चर्तिजः षट्कृत्वोह्वयत ऋतवः प्रत्यशृण्वन् ते पशुबन्धेनैव यज्ञक्रतुनोपपर्यावर्तन्त तौपौहन्स्तनपाण्डौ शिष्णमवाञ्चम् प्राणम् तस्मात् पशुबन्धस्य यज्ञक्रतोः षडृत्विजः सप्तकृत्वोह्वयत होत्राः प्रत्यशृण्वन् ताः सौम्येनैवाध्वरेण यज्ञक्रतुनोपपर्यावर्तन्त ता उपौहन् सप्तशीर्षण्यान् प्राणान् तस्मात् सौम्यस्याध्वरस्य यज्ञक्रतोः
सप्तहोत्राः प्राचीर्वषट् कुर्वन्ति दश कृत्वाह्वयत तपः प्रत्यशृणोत् तत्कर्मणैव संवत्सरेण सर्वैर्यज्ञक्रतुभिरुपपर्यावर्तत तत्सर्वमात्मानमपरिवर्गमुपौहत तस्मात्संवत्सरे सर्वे यज्ञक्रतवोपरुध्यन्ते तस्माद्दश होता चतुर्होता पञ्च होता षड्होता सप्त होता एकहोत्रे बलिगुम् हरन्ति हरन्त्यस्मै प्रजाबलिम् ऐनमप्रतिख्यातम् गच्छति य एवम् वेद प्रजापतिः पुरुषमसृजत सोऽग्निरब्रवीत् ममायमन्नमस्त्विति सो बिभेत् सर्वम् वै मायम् प्रधक्षतीति स एताकश्चतुर्होत्रेणात्मस्मरणानपश्यत तानजुहोत् तैर्वै स आत्मानमस्पृणोत् यदग्निहोत्रम् जुहोति एकहोतारमेव तद्यज्ञकृतमात्मोत्यग्निहोत्रम् कुसिन्धम् चात्मनस्पृणोति आदित्यस्य दशायुज्यम् गच्छति चतुर्नयति चतुर्होतारमेव तद्यज्ञकृतमात्मोति दर्शपूर्णमासौ चत्वारि चात्मनाङ्गानि स्पृणोति आदित्यस्य दशायुज्यम् गच्छति चतुर्नयति समित्पञ्चमी पञ्चहोतारमेव तद्यज्ञकृतमाप्नोति चातुम् मास्यानि लोमछवीम् मागुम् समस्थिमज्जानम् तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यम् गच्छति चतुर्नयति द्विर्जुहोति षड्होतारमेव तद्यज्ञकृतमाप्नोति पशुबन्धम् स्तनावाण्डौ शिष्णमवाञ्चम् प्राणम् तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यम् गच्छति चतुर्नयति द्विर्जुहोति समित्सप्तमी सप्तहोतारमेव तद्यज्ञक्रतुमाप्नोति सौम्यमध्वरम् सप्त चात्मनः शीरषण्यान् प्राणान् स्पृणोति आदित्यस्य च सायुज्यम् गच्छति चतुर्नयति द्विर्जुहोति द्विर्निमार्ष्टि द्विःप्राश्नादि दशहोतारमेव तद्यज्ञक्रतुमाप्नोति संवत्सरम् सर्वम् चात्मानमपरिवर्गज्ञस्पृणोति आदित्यस्य च सायुज्यम् गच्छति प्रजापतिरकामयत प्रजा जेजेति स तपोतप्यत सोऽहम् पर्वानभवत् स हरितः श्यावो भवत् तस्मात् स्त्रियन्तर्वत्नी हरिणी सती श्यावा भवति स विजायमानो गर्भेणातान्यत सदान्तः कृष्णश्यावो भवत् तस्मात्तान्तः कृष्णश्यावो भवति तस्यासुरेवाजीवत तेनासुनासुरानसृजत तदसुराणामसुरत्वम् य एवमसुराणामसुरत्वम् वेद असुमानेव भवति नैनमसृजहाति सोऽसुरान् सृष्ट्वापि देवा मन्यत तदनु पितृन सृजत तत्पितृणाम् पितृत्वम् य एवम् पितृणाम् पितृत्वम् वेद पितेवैव स्मानाम् भवति यन्त्यस्य पितरोऽहवम् स पितॄन् सृष्ट्वा मनस्यत् तदनु मनुष्यानसृजत तन्मनुष्याणाम् मनुष्यत्वम् य एवम् मनुष्याणाम् मनुष्यत्वम् वेद मनस्व्येव भवति नैनम् मनुर्जहाति तस्मै मनुष्यान्थसृजानाय दिवा देवत्राभवत् तदनु देवानसृजत तद्देवानाम् देवत्वम् य एवम् देवानाम् देवत्वम् वेद दिवा हैवास्य देवत्रा भवति तानि वा एतानि चत्वार्यम् भागुंसि देवा मनुष्याः पितरोऽसुराः तेषु सर्वेष्वम्भो नभ इव भवति य एवम् वेद ब्रह्मवादिनो वदन्ति यो वा इमम् विद्यात् यतोऽयम् पवते यदभिपवते यदभिसम्पवते
सर्वमायुर्यात् न प्रादुषः प्रमीयेत पशुमान् स्यात् निन्देत प्रजाम् यो वा इमम् वेद यतोऽयम् पपते यदभिपपते यदभिसम्पवते सर्वमायुरेति न पुरायुषः प्रमीयते पशुमान् भवति विन्दते प्रजाम् अध्यः पवते अपोभिपवते अपोभिसम्पवते अस्याः पवते इमामभिपवते इमामभिसम्पवते अग्नेः पवते अग्निमभिपवते अग्निमभिसम्पवते अन्तरिक्षात्पवते अन्तरिक्षमभिपवते अन्तरिक्षमभिसम्पवते आदित्यात्पवते आदित्यमभिपवते आदित्यमभिसम्पवते द्योः पवते दिवमभिपवते दिवमभिसम्पवते दिग्भ्यः पवते दिशोभिपवते दिशोभिसम्पवते स यत्पुरस्ताद्दाति प्राण एव भूत्ता पुरस्ताद्दाति तस्मात् पुरस्ताद्वान्तम् सर्वाः प्रजाः प्रतिनन्दन्ति प्राणो हि प्रियः प्रजानाम् प्राण इव प्रियः प्रजानाम् भवति य एवम् वेद स वा एष प्राण एव अथ यद्दक्षिणतो वाति मातरिष्वैव भूत्ता दक्षिणतो वाति तस्माद्दक्षिणतो वान्तम् विद्यात् सर्वादिश आवाति सर्वादिशो नु विवाति सर्वादिशो नु संवातीति स वा एष मातरिष्वैव अथ यत्पश्चाद्वाति पवमान एव भूत्ता पश्चाद्वाति ऊतमस्मा आहरन्ति ऊतमुपहरन्ति ऊतमश्नाति य एवम् वेद स वा एष पवमान एव अथ यदुत्तरतो वाति सवितैव भूत्तोत्तरतो वाति सवितेव स्वानाम् भवति य एवम् वेद स वा एष सवितैव ते य एनम् पुरस्तादाजन्तमुपवदन्ति य एवास्य पुरस्तात्पाप्मानः तागस्ते पघ्नन्ति पुरस्तादितरान् पाप्मनः सजन्ते अथ य एनम् दक्षिणत आजन्तमुपवदन्ति य एवास्य दक्षिणतः पाप्मानः तागस्ते पघ्नन्ति दक्षिणत इतरान् पाप्मनः सजन्ते अथ य एनम् पश्चादाजन्तमुपवदन्ति य एवास्य पश्चात्पाप्मानः तागस्ते पघ्नन्ति पश्चादितरान् पाप्मनः सजन्ते अथ य एनमुत्तरत आजन्तमुपवदन्ति य एवास्योत्तरतः पाप्मानः तागस्ते पघ्नन्ति उत्तरत इतरान् पाप्मनः सजन्ते तस्मादेवम् विद्वान् वीवनृत्येत प्रेम चलेत व्यस्येवाक्ष्यौ भाषेत मण्टयेदिव प्रार्थयेदिव शृङ्गायेतेव उतमोपवदेयुः उतमे पाप्मानमपहन्युरिति स यान् दिशकुम् सनिमेष्यन् स्यात् यदा तान् दिशम् वातो वायात् अथ प्रवेयात् प्रवाधावये सा तमेव रदितम् व्यूढम् गन्धमभिप्रत्यवते आस्यतञ्जनपदम् पूर्वाकीर्तिर्गच्छति दानकामा अस्मै प्रजा भवन्ति य एवम् वेद प्रजापतिः सोमगुम् राजानमसृजत तन्द्रजो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अथ हसीता सावित्री सोमगुम् राजानम् चकमे श्रद्धामुसचकमे साह पितरम् प्रजापतिमुपससार तगुम् होवाच नमस्ते अस्तु भगवः उपत्वायानि प्रत्वापद्ये सोमम् वै राजानम् कामये श्रद्धामुसकामयत इति तस्या उहस्थागरमलङ्कारम् कल्पयित्वा दशहोतारम् पुरस्ताद्व्याख्याय चतुर्होतारम् दक्षिणतः पञ्चहोतारम् पश्चात् षड्होतारमुत्तरतः सप्तहोतारमुपरिष्टात् संहारैश्चपत्निभिश्च मुखे लङ्कृत्या आस्यार्धम् बभ्राज
तागुम् होदीक्ष्योवाच उपमावर्तस्वेति तगुम् होवाच भोगन्तु म आचक्ष्व एतन्म आचक्ष्व यत्ते पाणाविति तस्या उहत्रेण वेदान् प्रददौ तस्मादुहस्त्रियो भोगमैव हारयन्ते स य कामयेत प्रियस्यामिति यम् वा कामयेत प्रियस्यादिति तस्मा एतग्रस्थागरमलङ्कारम् कल्पयित्वा दशहोतारम् पुरस्ताद्व्याख्याय चतुर्होतारम् दक्षिणतः पञ्चहोतारम् पश्चात् षड्होतारमुत्तरतः सप्तहोतारमुपरिष्टात् संहारैश्चपत्निभिश्च मुखे लङ्कृत्य आस्यार्धम् व्रजेत् प्रियो हैव भवति ब्रह्मात्मन्वत सृजत तदकामयत समात्मनापद्येजेति आत्मन्नात्मन्नित्यामन्त्रयत तस्मै दशमगुम् होतः प्रत्यशृणोत् स दशहूतो भवत् दशहूतो हवैनामैषः तम् वा एतम् दशहूतगुम् सन्तम् दशहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै सप्तमगुम् होतः प्रत्यशृणोत् स सप्तहूतो भवत् सप्तहूतो हवैनामैषः तम् वा एतगुम् सप्तहूतगुम् सन्तम् सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै षष्ठगुम् होतः प्रत्यशृणोत् स षड्भूतो भवत् षड्भूतो हवैनामैषः तम् वा एतगुम् षड्भूतगुम् सन्तम् षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै पञ्चमगुम् होतः प्रत्यशृणोत् स पञ्चहूतो भवत् पञ्चहूतो हवैनामैषः तम् वा एतम् पञ्चहूतगुम् सन्तम् पञ्चहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थगुम् होतः प्रत्यशृणोत् स चतुर्होतो भवत् चतुर्होतो हवैनामैषः तम् वा एतम् चतुर्होतगुम् सन्तम् चतुर्होतेत्यारिक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तमब्रवीत् त्वम् वै मेनेरिष्ठगुम् होतः प्रत्यश्रौषीः त्वयैनाख्यातार इति तस्मान्नुहैनाकश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रोषुः पुत्राणागुम् हृद्यतमः नेरिष्ठो हृद्यतमः नेरिष्ठो ब्रह्मणो भवति य एवम् वेद हरिः ॐ